सहस्रनामस्तोत्रं स्थिरः स्थाणुः प्रभुर्भीमः प्रवरोवरदोवरः सर्वात्मा सर्वविख्यातः सर्वसर्वकरो भवः यटीचर्मीषिकण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृतिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् कचरोगोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वीभूतभावनः उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः पवित्रं च माहांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूता आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमनक्षत्रसाधकः चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नगः महातपाघोरतपा अदिनोदीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगियोज्यो महाबीजो महारेता महाबलः सुवर्णरेताः बीजो बीजवाहनः दशुबहुस्तनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरबलोगणः गणकर्ता गणपतिर्दिग्वासाहकाम एव च मन्त्रवित्परमो मन्त्रः सर्वभावकरोहरः कमण्डलुदरो धन्वी बाणहस्तः कपालवान् शनिदग्निख्गीपट्टी श्रीचायुधीमहान् स्रुवहस्तः सुरूपश्च तेजस्तेजस्करोनिधिः उष्णीषि च सुवक्त्रश्च उदग्रो विनतस्तता दीर्घश्च हरिकेशश्च सुतीर्थकृष्णयेव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपी ऊर्ध्वरेता ऊर्ध्वलिङ्गर्ध्वशाहीनभस्तलः त्रिजटी चिरवासाश्च रुद्रः सेनापतिर्विभुः अहश्चरोनक्तञ्चरस्तिग्ममन्युः सुवश्च सः दैत्यहा कालो लोकदाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः सर्वकामश्च सर्वकामश्चतुष्पथः निशाचरः भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपाः पाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो हेतन्द्रितः अदर्शणो दर्शनात्मा यज्ञाः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तता तेजोपहारी बलः मुदितोऽतो जितोवरः गम्भीरगोषो गम्भीरो गम्भीरवाहनः न्यग्रदरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विक्ष्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो वडवामुकः उताशनसहायश्च सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जनो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिकिमुण्डी जटीज्वाली मूर्तिजोमूर्धगोबली वेणवीपणवीतालीकलिकालकटङ्कटिः नक्षत्रविग्रमतिर्गुणबुद्धिर्लयोगमः प्रजागतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजोबलचारी च महिचारी च श्रुतस्तता सूर्यतूर्यनिनादी च सर्वतोद्यपरिग्रहः व्यालरूपो गुहावासी गुहो मालीतरङ्गवित् त्रिदशस्त्रीकालद्बत्कर्म सर्वबन्धविमोचनः बन्धस्व सुरेन्द्राणां शत्रुविनाशनः सांख्यप्रसादः दुर्वासः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो तुल्यो यज्ञविभागवित् सर्ववासः सर्वचारी वासवासवोमरः हैमो हेमकरो यज्ञः सर्वधारीधरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहः कर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्ववशः कगः रौद्ररूपोऽंशुरादित्यो ब्रह्म बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्वयासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः सम्भग्नश्च सहस्रदः पक्षी च पक्षरूपश्च आतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यश्वक्तोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाकश्च षष्टिभागो गवां वज्रहस्तश्च विष्कम्बी मूतस्तम्बन एव च वृत्तवृत्तकरास्थालो मधुर्मधुकलोचनः वाचस्पत्यो वाचसेनो नित्यामाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमितस्तु निमित्तं च नन्दिर्नन्दकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहान्ता च कालो ब्रह्मपितामहः चतुर्मुखो महालिङ्गाश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता आध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोतनिषकरः दम्बो हेदम्बो वैदम्बो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्मबलवच्चक्र एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो वेदकारो मन्त्रकारो विद्वान्समरमर्दनः महामेघनिवासी च महागोरो वशीकरः अग्निज्वालो महाजालोऽतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तताङ्गुलुब्धश्च शोभनो निर्वग्रहः स्वस्तिदः स्वस्तिभावश्च भागीभागकरो लघुः दुःसङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महामूर्दा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्टश्च महाहनुः महानाशो महाकम्बुर्मग्रीवश्मशानभाक् महावक्षा महारस्को हृन्तरात्मा मृगालयः लम्बनो लम्बितोष्टश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानको महारोमो महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययोगिरिसादनः स्नेहनो स्नेहनश्चैव अजितश्च मुहामुनिः वृक्षकारो वृक्षकेतु रनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अर्थर्वशीर्षः सामस्य रुक्सहस्रामितेक्षणः यजुः पादभुजो गुय्यः प्रकाशा जङ्गमस्तता अमोघार्ता प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वकनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्तपतिः स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणोऽगणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गुणः लोकपालस्तता लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाकस्ताम्रोष्टो ह्यम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो ह्यदितिस्ताक्ष्यः सुविज्ञेयः सुशारदः परुष्वादयुधो देवोऽनुकारी सुबान्धवः स्तम्बवीणो महाक्रोध ऊर्ध्वरेता जलैशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी मायावीसुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता बंद च सुबन्धनविमोचनः सयज्ज्ञारिः सकामारीर्महान्द्रष्टो महायुधः बहुधा निन्दितः शर्वः शङ्करः शङ्करोदनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुद्ध्यो नीलाभश्च चेकितानो हविस्ततः अजय कपाच्य का कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्दुमकेतुः स्कन्दो वैश्रवणस्तथा दाता दाताशक्रश्च विष्णुश्चित्रस्त्वश्वाद्रुवोदरः प्रभावः सर्वगो वायुरर्यमासविता रविः पुशङ्गुश्च विदाता च भूतवाहनः विभुर्वर्णः विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो निलोऽनलः बलवांश्चोपशान्तश्च पुराणः पुण्यचुञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्ता सदः सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः हा। कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्चदः सारग्रीवो महाजतृरलोलश्च सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्टः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थलो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमालीसभावनः भूतालयो भूतपतिरहोरात्रमनन्दितः वाहिता सर्वभूतानां निलयश्च हिभुर्भवः अमोघः संयथ्योष्यो भोजनः प्राणधारणः धृतिमान्मतिमान्दक्षहः सत्प्रस्तश्च युगादिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहपालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जीता कामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःसरो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानोचरश्चलः आवेदनीय आदेशः सर्वगन्धसुकावहः तोरणस्तारणो वातः परिदीपतिकेचरः संयगोवर्धनो वृद्धो वतिवृद्धो गुणादिकः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिविसुपर्वर्णः आषाढश्च सुषाढश्च वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापतः हा। शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षररथयोगी च सर्वयोगी महाबलः सर्वयोगीमहाबलः सुमाम्नायोसमाम्नायस्तीर्थदेवो महारतः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कषः रत्नप्रभूतो रत्नाङ्गो महार्णवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तपोनिधिः व्यक्ता आरोहणो आरोहणोऽधीरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महो महानागो हनोहवधः न्यायनिर्वर्पणः पादः पण्डितो हचलोपनः बहुमालो बहुमालः शशिहरसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सपलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्ो जटादरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सः निवेदनः सुकाजातः युगन्धारो महादनुः गन्धपाली च भगवानुत्थानः सर्वका मन्तानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्ताली महान् छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी दण्डीकुण्डीविकुर्वणः हर्यक्षः कुकुबो वज्रीशतजिह्वः सहस्रपात् सरमुर्दा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतग्निपाशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्म कद्ब्रह्महि ब्रह्मविब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजास्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरंहामनोजवः चन्दनी पद्मनालाग्रहसुरभ्यत्तरणो नरः कर्णिकारमहासृग्विनीलमौलिः पिनाकदृत् उमापतिरुमाकान्तो जानवी दृदुमाधवः वरो वराहो वरदो वरेण्यः समस्तमहास्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रदानदृत् सर्वपार्श्वमुखश्चक्षो धर्मसाधारणो वरः चराचरात्मसूक्ष्मात्मा अमृतो गोवृषेश्वरः सार्ध्यशीर्वसुदादित्यो सवितामृतः व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः सङ्ख्यासमापनः कलाकाष्ठालवामात्रामहो मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमद्यस्तु निर्गमः सदसद्व्यक्तमव्यक्तं पितामातापितामहः स्वर्गद्वारां प्रजाद्वारां मोक्षद्वारां त्रिविष्टपं निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः गतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्दित्रिविक्रमो वैद्यो विरजो नीरजोमरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो ग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्रीप्रासानां प्रभुवो व्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गिशृङ्गप्रियो बभ्रूराजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसादनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः सावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्तोचिन्त्यः सत्यव्रतः शुचिः व्रतादिपः परमं ब्रह्म भक्तानां परमागतिः विमुक्तो विमुक्तोमुक्ततेजाश्च श्रीमां श्रीवर्दनो जगत् फलश्रुतिः यता प्रदानं भगवानिति भक्त्या स्तुतो मया यन्न ब्रह्मादयो देवविदुस्तत्त्वेन नर्षयः तोत्तव्यमर्च्यं वन्द्यं च कः स्तोष्यति जगत्प्रतिं भक्त्वा त्वेमं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽ्यनुज्ञानं सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिः स्तुवन्देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्बुक्तः प्राप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्म परमं ब्रह्मादिगच्छति ऋषयश्चैव देवाश्च स्तुतवन्त्येतेन तत्परम् स्तूयमानो महादेवस्तुष्यते नियतात्मभिः भक्तानुकम्पि भगवनात्मा संस्थाकरो बिभुः तथैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिकाः श्रद्धादानश्च बहुर्विजन्मभिः स्तवैः भक्त्या ह्यननमीशानां परमं देवं सनातनं कर्मणा मनसा वाच भावेनामिततेजसः शयनाजाग्रमाणश्वव्रजन्नुपविशंस्ततः उन्मिशन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवं स्तुवन्तः स्तूयमानाश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिरन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा ये तद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्नानिश्च लारुद्रे भक्तिरव्यविचारिणि तसैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्तीं परासिद्धिं तद्भागवत तेजसः ये सर्वभावानुगतः प्रपद्यन्ते महेश्वरं प्रपन्नमस्स देवः संसारात्तान् समुद्धरेत् एव एवमन्येऽपि कुर्वन्ति देवाः संसारमोचनं मनुष्याणामृते देवं नान्या शक्तिस्तपो इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासाः स्तुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत् गीयते च स बुद्ध्येश ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं तोषदं तत एवमत्पत्येन्ते ये एकभक्त्या तु शङ्करं या गतिः साङ्ख्ययोगानां व्रजन्त्येतां गतिं तदा सतमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकं चरेद्भक्तः प्राप्नुयादीप्सितं फलम् एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागतं महता तपसा प्राप्ता स्तण्डिना ब्रह्मसद्मनिः तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह नारायणाय साध्याय समादिष्टाय धीमते यमाः प्राह भगवान्साद्यो नारायणोच्युतः नाचिकेताय भगवानाह वैवस्वतो यमः मार्काण्डेयाय वार्ष्णेय नाचिकेतोऽभ्यभाषतः मार्काण्डेयान्मया प्राप्तो नियमेन जनार्दन तवाप्यहवमित्रग्नस्तवं दद्यां ह्यविश्रुतं स्वर्ग्यामारोग्यमायुष्यं धन्यं वेदेन संमितम् नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसाः पिशाच यातु दाना वा गुह्यका भुजग अपि यः पठितशुचिः पार्थब्रह्मचारीजितेन्द्रियः अभग्नयोगवर्षं तु सूक्ष्ममेधफलं लभेत् शिवार्पणमस्तु